नमस्कार विद्यार्थी मित्रांनो. आज आपण ट्रान्झिशनल करिक्युलम मधला संस्कृत वदतु संस्कृतमचा 5व्या दिवसाचा अर्थात फिफ्थ पॉइंट जो आहे तो आपण बघणार आहोत. याच्यामध्ये आहे संख्या प्रयोग. संख्या वेगळ्या. आपण एक साधारण 1 ते 100 अर्थात संस्कृतमध्ये जेवढी संख्यांची गणती म्हणजे त्या ठिकाणी आपण काउंटिंग करू शकतो, तेवढं इतर कोणत्याही लँग्वेजमध्ये करू शकत नाही. तुमच्या लक्षात येईल जाता. आपण सुरुवात बेसिक पासून करूयात. पहिले 1 पासून 1 त्याला एकम म्हटलं जातं. आता मी क्रमाने त्या ठिकाणी बोलणार आहे. ते इंग्लिश मधून त्या ठिकाणी तुम्ही समोर बघू शकता त्याच्यामध्ये. तर एकम, द्वै, द्वैलाच द्वौ पण काही ठिकाणी बोललं जातं. त्रीणी, चत्वारी, पंच, षड, सप्त, अष्ट किंवा त्याला अष्टौ पण म्हटलं जातं. नव आणि दश. हेच क्रमाने 1 2 3 4 5 6 7 8 9 10. 1 ते 10. बघा आता हे समजण्यासाठी एक जसं लहान मुलांना दाखवलं जातं काउंटिंग. एकम, द्वै, त्रीणि, चत्वारि, पंच, षट, सप्त, अष्ट, नव आणि दश. अर्थात हे जे आहेत हे संस्कृतमध्ये तुम्हाला वेगवेगळे काउंटिंग जे आहे हे उपयोगात येणार आहे जेव्हा संहिता ग्रंथांमध्ये कोणती तरी संख्या दिली जाईल. जसं षड ऋतवः. तर षड ऋतवः म्हणजे ऋतू 6 आहेत. तर तिथे षड शब्द आल्यानंतर आपल्याला कन्फ्युजन होऊ नये. त्याच्यासाठी संस्कृत संहिता ज्या आहेत त्या आपल्याला समजाव्यात म्हणून हे त्या ठिकाणी प्रयत्न आहे. देन एकादश, द्वादश, त्रयोदश, चतुर्दश, पंचदश, षोडश, सप्तदश, अष्टादश, नवदश, विंशति, 11, 12, 13, 14, 15, 16, 17, 18, 19 and 20. तर हे 11 ते 20 पर्यंत 11 to 20. देन एकविंशति, द्वाविंशति, त्रयोविंशति, चतुर्विंशति, पंचविंशति, षड्विंशति, सप्तविंशति, अष्टविंशति, नवविंशति, त्रिंशत्. 31, 21 to 30. 21, 22, 23, 24, 25, 26, 27, 28, 29 and 30. Then एकत्रिंशत्, द्वित्रिंशत्, त्रयोत्रिंशत्, चतुर्त्रिंशत्, पञ्चत्रिंशत्, षट्त्रिंशत्, सप्तत्रिंशत्, अष्टत्रिंशत्, नवत्रिंशत्, चत्वारिंशत्. 31 to 40. 31, 32, 33, 34, 35, 36, 37, 38, 39 and 40. 31 ते 40. देन एकचत्वारिंशत्. बघा शब्द पहिला बदलतोय फक्त बाकी तेच राहतंय. द्वाचत्वारिंशत्, त्रयोचत्वारिंशत्, चतुर्चत्वारिंशत्, पंचचत्वारिंशत्, षट्चत्वारिंशत्, सप्तचत्वारिंशत्, अष्टचत्वारिंशत्, नवचत्वारिंशत् and 50. 41 to 50. Then एकपञ्चाशत्, द्विपञ्चाशत्, त्रयोपञ्चाशत्, चतुःपञ्चाशत्, पञ्चपञ्चाशत्, षट्पञ्चाशत्, सप्तपञ्चाशत्, अष्टपञ्चाशत्, नवपञ्चाशत्, षष्टि. 51 to 60. एकषष्टिः, द्विषष्टिः, त्रयोषष्टिः, चतुष्षष्टिः, पञ्चषष्टिः, षट्षष्टिः, सप्तषष्टिः, अष्टषष्टिः, नवषष्टिः, सप्ततिः. 61 to 70. Then एकसप्ततिः, द्विसप्ततिः, त्रयोसप्ततिः, चतुःसप्ततिः, पञ्चसप्ततिः, षट्सप्ततिः, सप्तसप्ततिः, अष्टसप्ततिः, नवसप्ततिः, अशीतिः. 71 to 80. एकाशीतिः, द्वाशीतिः. द्वयो पण म्हटलं जाईल त्याला, द्वै पण म्हटलं जाईल. त्रयोशीतिः, चतुःशीतिः, पञ्चाशीतिः,
षट्शीतिः सप्ताशीतिः अष्टाशीतिः नवाशीतिः नवतिः 81 to 90. Then एकनवतिः द्विनवतिः त्रयोनवतिः चतुर्नवतिः पञ्चनवतिः षट्नवतिः सप्तनवतिः अष्टनवतिः नवनवतिः शतम् 100 91 to 100. अथवा त्याच्यानंतर एकम दशम शतम सहस्रम अयुतम लक्षम नियुतम कोटिः दशकोटिः. आपण बघा कोटी दशकोटी पर्यंत मराठी हिंदी याच्यामध्ये आपण ही संख्या काउंट करतो. पण संस्कृत मध्ये जसं मी तुम्हाला सांगितलं बघा आता त्याच्या पुढचं पण त्या ठिकाणी आहे. कोटी नंतर अर्बुदम रुंदम खर्वम निखर्वः शंखः पद्मः सागरः अंत्यम मध्यम परार्धम. म्हणजे तुम्ही जी इतर कोणत्याही लँग्वेज मध्ये त्या ठिकाणी एवढी संख्याची गणती जी आहे ती आलेली नाही. धन्यवाद. त्याआधी आपण पुन्हा एक व्हिडिओ जो आहे तो आपण बघूयात संख्येविषयीचाच. अत्र वयं संख्याविषये चर्चां कुर्मः. सर्वासु भाषासु संख्यापदानि सन्ति, परन्तु संस्कृते संख्यापदानाम् अनेकानि वैशिष्ट्यानि सन्ति. मुख्यं वैशिष्ट्यं संस्कृते संख्यानां लिङ्गशः भेदः अस्ति इत्येतदेव. प्रायेण अन्यासु भाषासु संख्यापदानां लिङ्गभेदः नास्ति, परन्तु संस्कृते संख्यापदानां लिङ्गभेदः अस्ति. न केवलं तत्, केचन संख्याशब्दाः नित्य एकवचनान्ताः सन्ति, केचन नित्य बहुवचनान्ताः सन्ति, केचन शब्दाः विशेषणानि अपि सन्ति. एवं विभिन्नानि वैशिष्ट्यानि सन्ति. वैशिष्ट्यानां विषये वयं पश्चात् चर्चां करिष्यामः. अधुना संख्यां किञ्चित् वयं परिचिनुमः. एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्ट. अष्ट इत्यस्य रूपद्वयमस्ति. अष्ट अथवा अष्टौ. नव दश. दशपर्यन्ताः शब्दाः मुख्याः. एकवारं पुनः उच्चारयामः. एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट अथवा अष्टौ नव दश. एकं पुष्पं. द्वे फले. त्रीणि वाहनानि. चत्वारि पुस्तकानि. पञ्च फलानि. षड् अङ्गुल्यः. सप्त पर्णानि. अष्ट चक्राणि. नव फलानि. दश पुस्तकानि. इदानीम् एते शब्दाः मुख्याः. इतः परम् एकैकं योजयित्वा पठामः. यदा दश संख्यया सह एकं योजयामः, यदा योजनं कुर्मः तदा सर्वस्थानेषु समानरूपाणि न भवन्ति. अतः तत्र जागरूकता अपेक्षिता. यथा दश इत्यनेन एकं योजयामः, एकदश इति न भवति, एकादश इति भवति. एवम् अग्रे अपि पठामः. एकादश
द्वादश त्रयोदश अत्र त्रिशब्दस्य त्रय इति रूपं भवति त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश अष्टादश न अष्टादश नवदश विंशतिः अग्रे गच्छामः एकविंशतिः द्वाविंशतिः त्रयोविंशतिः चतुर्विंशतिः पञ्चविंशतिः षड्विंशतिः तत्र षड् टकारस्य ड भवति षड्विंशतिः सप्तविंशतिः अष्टाविंशतिः नवविंशतिः अथवा एकोनत्रिंशत् नवविंशतिः अथवा एकोनत्रिंशत् त्रिंशत् एकत्रिंशत् द्वात्रिंशत् त्रयस्त्रिंशत् अत्र त्रयस् सकारः अस्ति श्रद्धा करणीया त्रयस्त्रिंशत् चतुस्त्रिंशत् पञ्चत्रिंशत् षट्त्रिंशत् सप्तत्रिंशत् अष्टात्रिंशत् नवत्रिंशत् अथवा एकोनचत्वारिंशत् नवत्रिंशत् अथवा एकोनचत्वारिंशत् चत्वारिंशत् एकचत्वारिंशत् द्विचत्वारिंशत् अत्र रूपद्वयमस्ति द्विचत्वारिंशत् अथवा द्वाचत्वारिंशत् त्रिचत्वारिंशत् अथवा त्रयश्चत्वारिंशत् तत्र त्रयश् इति शकारः अस्ति त्रिचत्वारिंशत् अथवा त्रयश्चत्वारिंशत् चतुश्चत्वारिंशत् पञ्चचत्वारिंशत् षट्चत्वारिंशत् सप्तचत्वारिंशत् अष्टचत्वारिंशत् अथवा अष्टाचत्वारिंशत् अत्र रूपद्वयम् अष्टचत्वारिंशत् अथवा अष्टाचत्वारिंशत् नवचत्वारिंशत् अथवा एकोनपञ्चाशत् पञ्चाशत् एकपञ्चाशत् द्विपञ्चाशत् अथवा द्वापञ्चाशत् त्रिपञ्चाशत् अथवा त्रयःपञ्चाशत् चतुष्पञ्चाशत् अथवा चतुःपञ्चाशत् पञ्चपञ्चाशत् षट्पञ्चाशत् सप्तपञ्चाशत् अष्टपञ्चाशत् अथवा अष्टापञ्चाशत् नवपञ्चाशत् अथवा एकोनषष्टिः षष्टिः एकषष्टिः द्विषष्टिः अथवा द्वाषष्टिः त्रिषष्टिः अथवा त्रयःषष्टिः अथवा त्रयःषष्टिः अत्र त्रिधा रूपाणि भवन्ति त्रिषष्टिः त्रयःषष्टिः त्रयःषष्टिः तत्र षकारद्वयं भवति त्रयःषष्टिः चतुःषष्टिः अथवा चतुष्षष्टिः षकारद्वयं चतुष्षष्टिः पञ्चषष्टिः षड्षष्टिः सप्तषष्टिः अष्टषष्टिः अथवा अष्टाषष्टिः नवषष्टिः अथवा एकोनसप्ततिः सप्ततिः एकसप्ततिः द्विसप्ततिः अथवा द्वासप्ततिः त्रिसप्ततिः अथवा त्रयःसप्ततिः अथवा त्रयःसप्ततिः रूपत्रयं त्रिसप्ततिः त्रयःसप्ततिः त्रयःसप्ततिः चतुःसप्ततिः
अथवा चतुस्सप्ततिः, पंचसप्ततिः, षट्सप्ततिः, सप्तसप्ततिः, अष्टसप्ततिः अथवा अष्टासप्ततिः, नवसप्ततिः अथवा एकोनाशीतिः, एकोनअशीतिः, एकोनाशीतिः, अशीतिः, एकाशीतिः, द्विअशीतिः मिलित्वा द्व्यशीतिः, त्रिअशीतिः, त्र्यशीतिः, अशीतिः, एकाशीतिः, द्व्यशीतिः, त्र्यशीतिः, चतुरशीतिः, पंचाशीतिः, षडशीतिः, षडशीतिः, सप्ताशीतिः, अष्टाशीतिः, नवाशीतिः अथवा एकोननवतिः, नवतिः, एकनवतिः, द्विनवतिः अथवा द्वानवतिः, त्रिनवतिः, अत्र त्रिनवतिः इति न भवति, त्रिनवतिः अथवा त्रयोनवतिः, चतुर्नवतिः, अत्रापि चतुर्नवतिः इति न भवति, चतुर्नवतिः, पंचनवतिः, षण्णवतिः, अत्र णकारस्य द्वित्वं, षण्णवतिः, सप्तनवतिः, अष्टनवतिः अथवा अष्टानवतिः, नवनवतिः अथवा एकोनशतं, शतम्। एवं शतपर्यन्तानां संख्यानां सामान्यतया उच्चारणं वयं कृतवन्तः। संख्यानां वैशिष्ट्यम् अस्ति इति आदौ उक्तम्। इदानीं किञ्चित् परिशीलयामः। संस्कृते संख्यासूचकपदानां चतुर्षु गणेषु विभागः भवितुम् अर्हति। एकतः चतुष्पर्यन्तानाम् एकः गणः, पञ्चतः नवदशपर्यन्तानाम् अन्यः गणः, विंशतितः नवनवतिपर्यन्तानाम् अपरः गणः, ततः उपरि विद्यमानानाम् अन्यः गणः। एकतः चतुष्पर्यन्तं ये संख्याशब्दाः सन्ति तेषाम् इदं वैशिष्ट्यं यत् तेषां त्रिषु लिङ्गेषु पृथक् पृथक् रूपाणि सन्ति इति। पश्यामः, एकशब्दस्य रूपाणि त्रिषु लिङ्गेषु पश्यामः। पुल्लिङ्गे एकः, स्त्रीलिङ्गे एका, नपुंसके एकं। प्रयोगः एकः पुरुषः, एका महिला, एकं पुस्तकम्। इकारान्तस्य द्विशब्दस्य रूपाणि पश्यामः। पुल्लिङ्ग स्त्रीलिङ्ग नपुंसकक्रमेण द्वौ, द्वे, द्वे, द्वौ पुरुषौ, द्वे महिले, द्वे पुस्तके। इकारान्तस्य त्रिशब्दस्य रूपाणि त्रयः, तिस्रः, त्रीणि। त्रयः पुरुषाः, तिस्रः महिलाः, त्रीणि पुस्तकानि। रेफान्तस्य चतुर्शब्दस्य रूपाणि पश्यामः। चत्वारः, चतस्रः, चत्वारि। चत्वारः पुरुषाः, चतस्रः महिलाः, चत्वारि पुस्तकानि इत्येवं एतेषां रूपाणि भवन्ति, प्रयोगश्च भवति। इदानीं द्वितीयविभागं पश्यामः। पञ्चतः नवदशपर्यन्तं ये संख्याशब्दाः सन्ति, यानि संख्यासूचकपदानि सन्ति, तेषाम् इदं वैशिष्ट्यं यत् तानि सर्वाणि पदानि नित्य बहुवचनान्तानि भवन्ति इति। अर्थात् तेषाम् एकवचनरूपाणि न भवन्ति, द्विवचनरूपाणि अपि न भवन्ति। तानि पदानि नित्य बहुवचनान्तानि भवन्ति। एतेषु संख्यापदेषु षड् शब्दः षकारान्तः भवति, षष् इति प्रातिपदिकम्। अन्यानि पदानि सर्वाणि नकारान्तानि भवन्ति। पञ्चन्,
सप्तन् अष्टन् नवन् इत्येवं तेषां प्रातिपदिकरूपाणि भवन्ति। पञ्च पुरुषाः पञ्च महिलाः पञ्च पुस्तकानि इति तेषां त्रिषु लिङ्गेषु समानानि रूपाणि भवन्ति। तेषां लिङ्गभेदः नास्ति इति अर्थः। तृतीयं गणं पश्यामः। 20तः 99 पर्यन्तं यानि संख्यासूचकपदानि सन्ति तानि नित्य एकवचनान्तानि भवन्ति तथा स्त्रीलिङ्गानि च भवन्ति। 20तः 99 पर्यन्ताः संख्याशब्दाः नित्यैकवचनान्ताः स्त्रीलिङ्गाश्च भवन्ति इति विशेषः। तत्र 20तः 29 पर्यन्तम् इकारान्ताः शब्दाः भवन्ति, मदिशब्दवत् रूपाणि भवन्ति। 30तः 59 पर्यन्तं तकारान्ताः शब्दाः भवन्ति, सरित् शब्दस्य रूपाणि यथा तथा रूपाणि भवन्ति। अन्तिमं गणं पश्यामः। 99तः उपरि संख्याशब्दाः ये सन्ति ते नित्य एकवचनान्ताः भवन्ति। सामान्यतया नपुंसकलिङ्गानि भवन्ति। तानि पदानि शतं, सहस्रं, लक्षम्, अयुतं, प्रयुतम् इत्यादि। कोटिशब्दः स्त्रीलिङ्गे भवति। एवं सामान्यतया संख्याशब्दानां चतुर्धा विभागः भवितुम् अर्हति। इदानीं कानिचन वाक्यानि परिशीलयामः। पञ्च इन्द्रियाणि सन्ति। संख्यात्मकम् उत्तरं यदा भवति तत्र प्रश्नरूपेण कति इत्यस्य प्रश्नवाचकस्य पदस्य प्रयोगं कर्तुं वयं शक्नुमः। तत्र इदं स्मरणीयं, कति इति पदं नित्य बहुवचनं पदम्। अस्यापि एकवचन द्विवचन रूपाणि न सन्ति। पञ्च ज्ञानेन्द्रियाणि सन्ति। कति ज्ञानेन्द्रियाणि सन्ति? पञ्च ज्ञानेन्द्रियाणि सन्ति। पञ्च वायवः सन्ति। कति वायवः सन्ति? पञ्च वायवः सन्ति। भोजने 6 रसाः सन्ति। भोजने कति रसाः सन्ति? भोजने 6 रसाः सन्ति। 4 वेदाः सन्ति। कति वेदाः सन्ति? 4 वेदाः सन्ति। आयुर्वेदस्य 8 अङ्गानि सन्ति। आयुर्वेदस्य कति अङ्गानि सन्ति? आयुर्वेदस्य 8 अङ्गानि सन्ति। नारायणस्य 10 अवताराः सन्ति। नारायणस्य कति अवताराः सन्ति? 7 धातवः सन्ति। कति धातवः सन्ति? संगीते 7 स्वराः सन्ति। संगीते कति स्वराः सन्ति? 9 ग्रहाः सन्ति। कति ग्रहाः सन्ति? 9 ग्रहाः सन्ति। यद्यपि आधुनिक शास्त्रानुसारं 8 ग्रहाः सन्ति, भारतीय शास्त्रानुसारं 9 ग्रहाः एव सन्ति। कति इति नित्य बहुवचनं पदमिति उक्तम्। अतः एकः सूर्यः अस्ति इति उत्तरम्। अस्य प्रश्नवाक्यम् एवं भवति, कति सूर्याः सन्ति? कति सूर्यः अस्ति इति वाक्यम् अशुद्धम्, यतः कति इति नित्य बहुवचनं पदम्। एकं मुखम् अस्ति। प्रश्नवाक्यं, कति मुखानि सन्ति? एका नासिका अस्ति। कति नासिकाः सन्ति? 2 कर्णौ स्तः। कति कर्णाः सन्ति? 2 हस्तौ स्तः। कति हस्ताः सन्ति? 2 पादौ स्तः। कति पादाः सन्ति? एवं अस्य प्रश्नपदस्य
प्रयोगः भवति। इदानीं दीर्घाणां संख्यानां किञ्चित् परिशीलनं कुर्मः। पश्यामः, एकाधिकं शतम् एतादृश संख्यापदस्य द्विधा प्रयोगः भवितुमर्हति। एकम् अधिकपदेन, अपरम् उत्तरपदेन। एकाधिकं शतम् अथवा एकोत्तरं शतम्। एवमेव द्व्यधिकशतम्, द्व्यधिकशतम् अथवा द्व्युत्तरशतम्। एवमेव त्र्यधिकशतम् अथवा त्र्युत्तरशतम्। पञ्चाधिकं शतम् अथवा पञ्चोत्तरशतम्। अष्टाधिकशतम् अथवा अष्टोत्तरशतम्। अन्यानि कानिचन संख्यापदानि पश्यामः। 200, 300, 400, 500, 1000, 20+200 अथवा 20+200, 16+300 अथवा 16+300, 25+400 अथवा 25+400, 50+500 अथवा 50+500। इदानीं त्रीणि संख्यास्थानानि यत्र भवन्ति तादृशानि पदानि परिशीलयामः। एतेषां त्रिधा प्रयोगः भवितुम् अर्हति। यथा 47+900। एकवारमपि 47+900 इति एकविधम्। द्वितीयविधम् 47+900। एकवारमपि 47+900। तृतीयप्रकारः 1000–947। सामान्यतया संस्कृते संख्यानां वामतो गतिः इति प्रमाणमस्ति। अतः वामतः तस्य गणना क्रियते, दक्षिणतः अपि गणना क्रियते, परन्तु आधिक्येन वामतः एव क्रियते। इदानीं प्रकारत्रयस्यापि परिशीलनं कुर्मः। अपरं संख्यापदं पश्यामः। 80+800। 80+800 अथवा 80+1800 अथवा 1000–880। अपरं पश्यामः। 10,200+200। 10,200+200 अथवा 10,000–2000। 10,000–2000 अथवा 2,200–10। 23+700+300 अथवा 23+3700 अथवा 3,723। 17,100+200। 17,100+200 अथवा 17,120 अथवा 2,117। अन्तिमं पश्यामः। 17,000+200 अथवा 2,017। एवम् अस्मिन् पाठे संख्याशब्दानां रूपाणि, तेषां सविशेषताः, प्रयोगांश्च वयं दृष्टवन्तः। इदं स्मरणीयम्, एतेषां सर्वेषां संख्याशब्दानां 7
विभक्तिषु रूपाणि भवन्ति तानि रूपाणि वयम् अग्रे पठिष्यामः। इतोपि संख्यानाम् अभ्यासं कृत्वा अस्माकं ज्ञानं वयं वर्धयामः। अधुना दशगुणितानां संख्यानां कञ्चित् श्लोकं पठामः। प्रथमं स्थानानां नामानि पठामः। 1 10 100 सहस्रम् अयुतम् अयुतं नाम दशसहस्रं लक्षं नियुतं नियुतं नाम दशलक्षं कोटिः अर्बुदं वृन्दं गर्वः निखर्वः शङ्खः पद्मः सागरः अन्त्यं मध्यं परार्धम्। एवम् एकतः परार्धपर्यन्तानां संख्यास्थानानां दशगुणितानां संख्यास्थानानां परिचयं वयं प्राप्तवन्तः। अधुना श्लोकरूपेण किञ्चित् उच्चारयामः। 1 10 100 चैव सहस्रमयुतं तथा लक्षं च नियुतं चैव कोटिरर्बुदमेव च वृन्दं खर्वो निखर्वश्च शङ्खः पद्मश्च सागरः अन्त्यं मध्यं परार्धं च दशवृद्ध्या यथाक्रमम्। एवम् अस्मिन् पाठे संख्यापदानां रूपाणि तेषां वैशिष्ट्यानि प्रयोगांश्च वयं दृष्टवन्तः। नित्य अभ्यासेन संख्यासम्बन्धं ज्ञानं वयं वर्धयामः। अग्रिमे पाठे पुनः धन्यवादः।